अथ श्रीसुब्रह्मण्यकरावलम्बनस्तोत्रम् हे स्वामीनाथ करुणाकरदीनबन्धो श्रीपार्वतीशमुखपङ्कजपद्मबन्धो श्रीशादिदेवगणपूजितपादपद्मा वल्लीसनाथ मम देहि करावलम्बम् देवादिदेवनुतदेवगणाधिनाथ देवेन्द्रवन्द्यमृदुपङ्कजमञ्जुपाद देवर्षिनारदमुनीन्द्र सुगीतकीर्ते वल्लीसनाथ मम देहि तस्मात् प्रदानपरिपूरितभक्तकाम श्रुत्यागमप्रणववाच्य निजस्वरूप वल्ली सनाथमम देहि करावलम्बं क्रौञ्चासुरेन्द्रपरिखण्डनशक्तिशूल पाषादिशस्त्रपरिमण्डित दिव्यपाणि श्रीकुण्डलीशधृततुण्डश्रीकीन्द्रवाहा वल्लीसनाथमम देहि करावलम्बं देवादिदेवरथमण्डलमध्यवेद्या देवेन्द्रपीठनगरं दृढचापहस्तं शूरं निहत्य सुरकोटिभिरीड्यमाना

पञ्चाक्षरादिमनुमन्त्रितगाङ्गतोयै पञ्चामृतेः प्रमुदितेन्द्रमुखैर्मुनीन्द्रैः पट्टाभिषिक्तहरि उक्तपरासनाथ वल्लीसनाथ मम देहि करावलम्बं श्रीकार्तिकेयकरुणामृतपूर्णदृष्ट्या कामादिरोगकलुषीकृतदुष्टचित्तं भक्त्वा तु मामवकलाधरकान्ति कान्त्या वल्ली देहि करावलम्बं सुब्रह्मण्यकरावलम्बं पुण्यं यः पठन्ति द्विजोत्तमाः ते सर्वे मुक्तिमयान्ति सुब्रह्मण्यप्रसादतः सुब्रह्मण्यकरावलम्बमिदं प्रातरुत्थाय पठेत् कोटिजन्म पापं तक्षणादेव नश्यति इति श्रीसुब्रह्मण्यकरावलम्बनं स्तोत्रं सम्पूर्णम्